नमो नमः सर्वेभ्यः सर्वेषां स्वागतम्। अहम् अविनाश वैद्य। अहं संस्कृत भारत्या संभाषण वर्ग कृतम्। अहं साप्ताहिक मेलने अपि सम्मिलिता भवामि। आदौ ध्येयमन्त्रस्य गायनेन कार्यक्रमस्य आरम्भं कुर्मः। क वा का अनुगायति? अहम् अनुगायामि महोदय। अस्तु। पठामि संस्कृतं नित्यं, पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो, संस्कृतस्य सदा भक्तो, वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्, संस्कृतस्य कृते यजन्, आत्मानमाहुतं मन्ये, आत्मानमाहुतं मन्ये। वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। धन्यवाद भगिनी। अद्य फेब्रुवरी मासस्य 28 दिनाङ्कः। एतत् दिनं राष्ट्रीय वैज्ञानिकं दिनम् अस्ति। अस्मिन् दिने 1928 वर्षतमे 1928 अस्माकं देशस्य महान् वैज्ञानिकेन चंद्रशेखर वेंकटरामन महोदयेन रामप्रभाव नाम एक वैज्ञानिक आविष्कार कृत। एतस्य कृते तस्मै 1930 वर्षतमे 1930 नोबेल पुरस्कार प्रदत्तः। अतः संस्कृत भारती अक्षर भागेन संस्कृत वैज्ञानिकं भाषा एतच्च विषये चर्चा आयोजिता अस्ति। इदानीम् उद्घाटन भाषणस्य कृते अहं जनार्दन महोदयम् आह्वयामि। जनार्दन महोदय अस्माकं गणस्य आचार्यः। तस्य प्रेरणेन मार्गदर्शनेन च गणस्य साप्ताहिक मेलनं प्रचलति। जनार्दन महोदय। हरि ओम, नमस्कारः सर्वेभ्यः। गुड इवनिंग एंड वेलकम टू ऑल ऑफ यू। सभी उपस्थित श्रोताओं का स्वागत है। आज जैसे अविनाश महोदय ने अभी अभी बताया, राष्ट्रीय विज्ञान दिवस, नेशनल साइंस डे, ऐसे हम भारतवर्ष में मनाते हैं, क्योंकि ये चंद्रशेखर वेंकटरामन महोदय, जिन्होंने विज्ञान के क्षेत्र में बहुत सारे आविष्कार किए, और रामन इफेक्ट ये हमने स्कूलों में पढ़ा है, पुस्तकों में लिखा हुआ है। इसके आधार पर उनको नोबेल प्रशस्ति, नोबेल पुरस्कार प्रदान किया गया। तो ऐसे देशभक्त वैज्ञानिक के जन्मदिन को हम प्रेरणात्मक रूप से राष्ट्रीय विज्ञान दिवस का आचरण करते हैं। आप लोग आप में से बहुजन, many of you will be conversing in Sanskritam because you have been involved with Sanskrit Bharati for some time or long time, or being involved or want to be involved.
you may also understand and speak in सरल संस्कृतम. और कुछ श्रोता अभी तक आरंभ नहीं किए होंगे, जो लोग संस्कृत में बात करना चाहते हैं, विविध कारणों से आपको रुचि है लेकिन अभी तक आपने आरंभ नहीं किया है, तो सभी का इस सत्र में स्वागत है संस्कृत भारती के पक्ष से. कार्यक्रम के उद्घाटन के पूर्व संस्कृत भारती की परंपरा है कि हम भारत माता की और भारत का वंदन करके उद्घाटन का आरंभ करते हैं. इसलिए मैं श्लोक से भारत माता का वंदन करता हूं. रत्नाकरा धौतपदां हिमालय किरीटिनीं ब्रह्मराजर्षि रत्नाढ्यां वंदे भारत मातरम्. उत्तरं यत् समुद्रस्य हिमाद्रश्चैव दक्षिणं वर्षं तद् भारतं नाम भारती यत्र सन्ततिः. छन्दश्री महोदय, किमपि स्पॉटलाइट परिवर्तनं करणीयं वा? भवान् अधुना दृश्यते. अस्तु. पुनः एक बार सभी श्रोताओं का स्वागत है इस सत्र में. इस सत्र का आयोजन इसलिए किया गया है कि हम सब संस्कृत कैसे वैज्ञानिक है और संस्कृत में विज्ञान क्या विद्यमान है. That means how is Sanskritam scientific and what sort of science is propounded by, that means has been elaborated in Sanskrit. So this is not something that starts in the recent past, but because of our country's rich and high cultural values and heritage, we have been a scientific society since time immemorial. अनादि काल से हमारी जीवन शैली, हमारे विचार, हमारा आध्यात्म सभी वैज्ञानिक ही रहा है. The philosophies and the darshanas which we have may be thought as religious texts because of aberration or because of the mindset that is introduced by Western thinking, but our philosophies are themselves very scientific. Even the Advaita philosophy or any of the philosophies which we have are all based on scientific facets. They are all based on scientific theories. So this may raise a question. So the scientific basis of all our knowledge systems is because of the fact that Samskrita Bhasha, or the form, format, structure and the linguistics of Sanskritam itself is very scientific. यदि किसी को ध्वनि नहीं आ रही है तो आप कृपया पुनः संपर्क लगाएं. आप लॉग आउट करके लॉग इन करें तो आपको ध्वनि आ जाएगी. So this facet, इस तथ्य को, संस्कृत के बारे में इस तथ्य को यदि हम जानना चाहें तो हमें स्वयं संस्कृत भाषा में ज्ञान प्राप्त करना आवश्यक है. संस्कृत को जानना आवश्यक है. संस्कृत के बारे में भी जानना आवश्यक है. आपने बहुत जगह सुना होगा कि इस ग्रंथ में आर्यभट्ट ने इस विषय के ऊपर चर्चा किया है कि गुरुत्वाकर्षण कैसे होता है, how gravitational force works. This has been discussed in such and such, Surya Siddhanta or Pancha Siddhantika text of Varamihira. So many theories have been propounded. But do we actually know where it is propounded and how it has been explained and why it is so simple and so accessible to everyone? So this session will give you insight into some of the examples of where science as we know today, which is actually not the full or complete representation of science, because our
earlier viewpoint of science is very broad-based, is universal in the true sense of the term. So that facet of how our universal and broad-based scientific temperament has been elucidated in the texts of our scientists. Actually, all the rishis of our parampara, of the Sanatana parampara, are actually scientists, because if you go and look at the history of the so-called science that we have today from Western civilization, there also you will see the clergy and the Catholic Church, and a lot of them, they were involved in scientific experimentation, and then whatever they made as a format with certain boundaries is today considered as textbook science, and then the syllabus of universities of science graduation, post-graduation, and so on. But in the Indian heritage, हमारी परंपरा में विज्ञान का स्थान उससे भी बहुत बहुत विशाल है। ये इस विशालता की दृष्टि से हम आज हमारी परंपरा की विज्ञान के कुछ अंशों को काफी विस्तार से, थोड़ा बहुत विस्तार से, काफी विस्तार से करेंगे तो काफी समय लगेगा, लेकिन 1 घंटे के अंदर जितना विस्तार हो सकता है ऐसे कुछ अंशों का हम आज की आलोचना करेंगे, उनका साक्षात्कार करेंगे, उनका एक्सप्लेनेशन भी होगा कि ये संस्कृत में कैसे बताया गया है, हाउ इट हैज बीन कंडेंस्ड and how you can apply your scientific thinking to that and understand it very well. So we again welcome you all, सबका इस सत्र में स्वागत करते हैं, और मैं सूत्र संचालकों को प्रार्थना करता हूं कि आगे का कार्यक्रम आरंभ करें। धन्यवाद, नमस्कार। इस कार्यक्रम में आप संस्कृत सुनेंगे, अंग्रेजी हिंदी में भी आप सुनेंगे, मराठी में भी आप सुनेंगे, और जो संस्कृत इसमें बोला जाएगा वो बहुत सरल होगा, इसलिए आप शब्दों के ऊपर यदि ध्यान देंगे तो आपको स्वयं ही अर्थ समझ में आ जाएगा। जयतु संस्कृतम, जयतु भारतम। नमस्कार। धन्यवाद जनार्दन महोदय, बहु सम्यक् विषय बोधितवान् महोदय। संस्कृत भाषा कथं वैज्ञानिका भाषा अपि अस्ति इदानीं वयं ज्ञातवन्तः। अधुना अपेक्षा जैन भगिनीम् आह्वयामि। सा वेदेषु प्राकृतिक चिकित्सा विषये प्रस्तुतिं करिष्यति। अपेक्षा जैन भगिनी। नमो नमः सर्वेभ्यः। अहं स्क्रीन शेयर करोमि। आज मैं आपको प्राकृतिक चिकित्सा वेदों में कहाँ पाया जाता है और किस रूप में पाया जाता है, उन कुछ श्लोकों का विवरण करूंगी। प्राचीन काल में प्राकृतिक चिकित्सा और आयुर्वेद दोनों समान थे, एक जैसे, एक ही थे। प्राकृतिक चिकित्सा कोई चिकित्सा पद्धति नहीं है, यह एक जीवन शैली है, एक तरीका है जिसके द्वारा आप एक स्वस्थ जीवन व्यतीत कर सकते हैं। इसमें धूप, हवा, मिट्टी, पानी, वायु, इन सब का प्रयोग करके यदि आप अस्वस्थ हैं तो पुनः स्वस्थ हो सकते हैं। मैं आरंभ करूंगी, संस्कृत में ही बोलूंगी, यदि किसी को कोई कठिनाई है तो मुझसे जरूर पूछ लें। प्राकृतिक चिकित्सा भारतस्य बहु पुरातनी विद्या अस्ति। पूर्वस्मिन् काले आयुर्वेद प्राकृतिक चिकित्सा च सम्मिलिताः आसन्। अधुना एते पृथक् स्तः। प्राकृतिक चिकित्सा वस्तुतः स्वस्थ जीवन विधानस्य उद्देश्ये अस्ति। प्रकृत्या सह संज्ञानं कृते अस्ति इति वयं जानीमः। प्राकृतिक चिकित्सा प्रतिषेधक प्रिवेंटिव चिकित्सा पद्धति अस्ति। एतस्मिन् आकाशः, वायु, अग्नि, जलं, पृथ्व्या च समग्र रूपेण आरोग्याय चिकित्साः सन्ति। वेदेषु प्राकृतिक चिकित्सा, प्राकृतिक जीवन विधानाय च बहवः श्लोकाः सन्ति। ऋग्वेदे आकाश तत्वं पिता
पृथ्वी तत्वं जननी च प्रतिरूप लक्ष्यति। वायु तत्वे प्राणायाम, योगासनम, ध्यानम, समाधि इति सन्ति। तत् विषयाय बहवः ग्रन्थाः श्लोकाः च सन्ति। वेदे सूर्य अग्नि तत्वस्य अभिव्यक्ति अस्ति। प्राणः प्रजानामुदयत्येष सूर्यः। अर्थ सूर्य प्रजायाः प्राणस्य रूपेण उदय भवति। भीषजां सुभिषक्तमा। अथर्ववेदे जलं चिकित्सकानां चिकित्सकः अस्ति। सर्वेण ज्येष्ठ चिकित्सकः इति गृहीत अस्ति। प्राकृतिक चिकित्से मृत्तिकया अपि चिकित्सा अस्ति। उपजीविका उभद्रन्ति समुद्रादधि भेषजं तदा स्रावस्य भेषजं तदु रोगमशीषमत। अर्थ समुद्रस्य मृत्तिका रोगनाशकः अस्ति। रक्तप्रवाहान् अपि बन्धते। अनेक रोगानां उपचार च सन्ति। प्राकृतिक चिकित्सा प्रतिषेधक चिकित्सा अस्ति। द्वे श्लोकौ उदाहरण रूपेण वदामि। तन्मना भोजनगतः चित्तः। भोजनं पूर्णधारणया खादेयुः। चित्तिना our thoughts भोजनं पाचन व्यवस्थां च रजति। It affects our thoughts. The thoughts affect our food and our digestive system. भावात्मक नकारात्मक चिंतन भोजनाय कृतज्ञता सर्वः चित्ति आत्मान पाचन व्यवस्थां रजते। व्यायामात् लभते स्वास्थ्यं दीर्घायुष्यं बलं सुखम् आरोग्यं परं भाग्यं स्वास्थ्यं सर्वार्थ साधनम्। अर्थ व्यायामात् सर्वस्य स्वास्थ्य दीर्घायु बल सुखं प्राप्नुवन्ति। आरोग्यं परं भाग्यं। यदि स्वस्थ भवति तर्हि सर्वाणि कार्याणि सम्यक् रूपेण कर्तुं शक्नुवन्ति। अन्तिमे समदोषः समाग्निश्च समधातुमलक्रियाः प्रसन्नात्मेन्द्रियमनः स्वस्थ इत्यमिधीयते। अर्थ क्षम्यतां तत् श्लोकः प्राकृतिक चिकित्साय मूल सार अस्ति। तत् सुश्रुत संहितया संग्रहित अस्ति। अर्थ शरीरस्य दोष इत्युक्ते प्राणशक्ति, अग्नि इत्युक्ते जठराग्नि, भूताग्नि धात्वग्नि, धातु इत्युक्ते रक्त, स्नायु, मज्जा, मेद, अस्थि, रस, शुक्र, मल इत्युक्ते मूत्र, पुरीश, स्वेद सर्वे निपुणं संतुलित अस्ति। तदनन्तरम् आत्मा, चेतना, चित्त च प्रसन्न सन्ति। तत् अवस्थां स्वास्थ्य इति उच्यते। वर्ल्ड हेल्थ ऑर्गनाइजेशन संघटनः अपि तत् श्लोकेन स्वास्थ्यायः परिभाषा अगृह्णात्। धन्यवाद। धन्यवाद पल्लवी भगिनी। सुंदरी प्रस्तुति। पुरा भारत देशे प्राकृतिक चिकित्सा एव प्रचलति स्म। संस्कृत एव विज्ञानस्य भाषा आसीत्। इदानीम् अहं पल्लवी देशपांडे भगिनीम् आह्वयामि। भारतीय विज्ञानस्य गरिमा अस्मिन् विषये विवरणं करिष्यति सा। पल्लवी देशपांडे भगिनी। नमो नमः। स्क्रीन शेयर करोमि। दृश्यते वा? स्क्रीन दृश्यते? दृश्यते भगिनी। आम्। सर्वेभ्यः नमो नमः। शुभसायं। मम नाम पल्लवी देशपांडे। अद्य अहं भारतीय विज्ञानस्य गरिमा प्रदर्शनस्य यथामति प्रयत्नं करोमि।
आधुनिक विज्ञाने यत्किमपि दृश्यते तत् अधिकतमः सर्वपुरातनवाङ्मये निबद्धः अस्ति। अद्य वयं कतिचन उदाहरणानि पश्यामः। डीलिङ्ग् वित् डिस्टिलेशन् सन्धानी। प्राचीनकाले सन्धानी प्रक्रिया कृते तीर्यक्पतनयन्त्रस्य प्रयोगम् अकुर्वन्। उपरि स्थितः घटेः पदार्थं स्थापयति, द्वितीयघटे शुद्धपदार्थं सङ्गृहीतं करोति। रसरत्नसमुच्चये तस्य श्लोकः अस्ति, क्षिपेद्रसं घटे दीर्घे नताधोनाम संयते तन्नाम निक्षिपैदन्य घटकुक्षन्तरे खलु तत्र रुदुध्वा मृदा सम्यग् वदने घटयोरधः अधस्ताद्रसकुम्भस्य ज्वलयेत् तीव्रपावकम् इतरस्मिन् घटे तोयं प्रक्षिपे स्वादु शीतलं तिर्यक्मात्तनमेतद्धि वर्तिकेयद्धि धीयते. Meaning, place the chemical in the vessel provided with a long tube inserted in an inclined position which enters the interior of another vessel arranged as a receiver. Here it is the Dirgha Ghata, Natadhonam means the bent inclined position one, and the other one, the lower one is the where which is the receiver. The mouth of the vessel and the joint should be fastened with clay and cloth. It is described here. Tatra rududhva mrida samyak vadane ghatoyaradha. Now put a strong fire at the bottom of the vessel containing the chemicals while the other vessel is in cold water. This apparatus is used for distillation. The adhastra rasakumbhasya jwalat yeti tivra pavakam and itarasmin gate toyam prakshipe swadu shitalam. That is what it is defined in this shloka. एतद् यन्त्रात् वयं निर्मल शुद्ध पारदः तथा सुगन्धित पुष्पाणां सुगन्ध द्रव्यरूपेण प्राप्तुं शक्नुमः. Then second is battery विद्युत् कोशः. एतत् चित्रं पुरातन विद्युत् कोशस्य अस्ति. महोदय पल्लवी भगिनी, आम्. benefit of the listeners, सभी प्रेक्षकों के रुचि अनुसार जी पहले का अंश देखा डिस्टिलेशन के बारे में, शुद्धिकरण के बारे में. आपकी वॉइस क्लियर नहीं है, प्लीज वापस बोलिए. तो इससे पहले का जो अंश आपने देखा जी जी डिस्टिलेशन के बारे में आपने पल्लवी जी ने तो श्लोकों के आधार पे उसका क्या प्रोसेस है, ये ग्रंथ में कैसे लिखा है, उसका उन्होंने पूरा विश्लेषण किया. और आप देखेंगे कि हर एक शब्द, एक एक जो शब्द उस श्लोक में वो अर्थमय, अर्थपूर्ण है. सो इफ यू राइट चैप्टर ऑन डिस्टिलेशन, इट मे बी 2 or 3 pages, but each of the words, each of the terms used in these shlokas, they have been written with so much creativity and so much scientific basis that the complete 3 shlokas will cover all the details which is required for the process. So if we know the language, which is the key to understanding this, then the complete process of how it is to be done will become extremely clear in the minds of the reader. So that is the speciality of how science has been explained and science has been captured in shloka format in all our granthas. So all the Sanskrit granthas are shlokas because they can be committed to memory, because we have an oral tradition, Shruti Parampara. There was no need to write during the times of our forefathers, because everything was transmitted through oral tradition in a Guru Shishya Parampara. So the Shishyas used to learn the shlokas, and by keeping it in their memory, that means there is no need to open reference books again and again. So the scientists of those time will have all the books in their memory, and using that, they will, progress in their scientific journey and make more and more discoveries. So at the end of the session, after Pallavi Bhagini explains everything, you can put all the questions you have in the chat box. आप सभी chat में जो भी प्रश्न है वो डाल सकते हैं, और इस सत्र के अंत में जितना समय मिलेगा उतना में जिन लोगों ने यहाँ
आज प्रस्तुति की है वो सभी आपके प्रश्न का उत्तर देने का प्रयास करेंगे। धन्यवाद। धन्यवादः महोदय। The second is the battery, विद्युत् कोशः। एतत् चित्रं पुरातन विद्युत् कोशस्य अस्ति। अत्र मृण्मये पात्रे विविधरसायनानि स्थापयित्वा विद्युत् उत्पादयति। एतस्य वर्णनम् अगस्त्यसंहितायां दृश्यते। संस्थाप्य मृण्मये पात्रे ताम्रपत्रं सुसंस्कृतं छादयेत् शीघ्रवेन चार्द्राभिः काष्ठापांशुभिः दस्तालोष्टो निधातव्यः पारदाच्छादितस्ततः संयोगजायते तेजो मित्रावर्णसंगीतम्। Place the copper plate in an earthen pot. मृण्मये पात्रे ताम्रपत्रं संस्थाप्य. Cover it with copper sulfate and moistened sawdust. Chadaye chikhigriven, copper sulfate, and chardrabhi, ardra means moistened, and kashta pansubhi means the sawdust. So then spread zinc powder and cover it with mercury. Due to chemical reaction, positive and negative electrodes are produced. So the staloshta, that is the zinc powder, is being placed. Then paradachaditan, mercury is being it is being covered with mercury, and then when the chemical reaction sayoga jayate, then mitra varuna sangeetam, that is the negative and positive electrodes are produced. It is further said that this moistened, the water in this sawdust is decomposed into oxygen and hydrogen. When this battery was practically made, it was found that open circuit voltage of this was 1.138 volts on the voltmeter, and a short circuit current measured on the milliammeter was 23 milliamperes. And 100 pots means evam shatanam kumbhanam sanyogam krutva vayam jalabhangeena pranadata vayuhu oxygen udana vayuhu hydrogen cha praptum shaknumaha. Tasya shlokah asti anane jalabhangosti pranadaneshu vayushu evam shatanam kumbhanam sanyoga karya kruta sprutah. If we use the power of 100 earthen pots on water, then water will change its form into life-giving oxygen and floating hydrogen. Earth is sphere. I have taken examples from different fields. Earth is sphere. Mahihi golah asti. Surya siddhante etat shlokah varnayat कि सर्वत्रैव मही गोले स्वस्थानम् उपरि स्थितं मन्यते खे यतो गोलस् तस्य कोर्ध्वं वादः. As the earth is round, every person considers himself at the top of the earth. Upari sthitam manyate, and where he or she is standing. So downward direction is the towards the center of the earth for everyone. Then we have size of atom, anu matra. Adhunik Vijnane atom size is given to be 1 into 10 to the power minus 10 meter, that is 1 angstrom unit. Shweta Shwaropanishade अस्मिन् श्लोकः अस्ति बालाग्र शतभागस्य शतधा कल्पितस्य च भागो जीवः सविज्ञेयः स चानन्त्याय कल्पते. If the tip of the hair were to be divided into 100 parts, balagra shatabhagasya, and each part was divided into 100 more parts, shatadha kalpitasya, that would be the dimension of the jiva, the smallest particle existing, that is the atom. So that equals to the present day estimate of size of atom in the angstrom unit. That is, if we take the cross section of the hair, divide it into 100 parts, take one part of the 100 and again divide it into 100 parts. So whatever the smallest particle, that is the size of the atom, and which comes out to be 10 raised to minus 10 meters, that is 1 angstrom unit. Then dispersion of light. In modern science, it was discovered by Sir Isaac Newton. तत्पूर्व ऋग्वेदस्य अस्मिन् श्लोके सूर्यस्य रश्मे सप्तवर्णाः सन्ति इति ज्ञायते. अदुक्षत्पिप्युषिमिषमूर्जं सप्तपदिमरिः सूर्यस्य सप्तरश्मिभिः. Where the 7 rays of sun fall, there I live with my family. सूर्यस्य एकवर्णीय रश्मि यदा पारदर्शकमाध्यमे व्यक्ति उदाहरण वातावरणे उन्मज्जति, ते सप्तवर्णीय रश्म्यः दृश्यते. परन्तु वयं श्वेतनीलवर्ण द्रष्टुं शक्नुमः. This is due to
only the blue light is scattered more by the dust particles in the atmosphere, and the Anya Varna are not scattered. So this process of scattering of light and why do we see the sky blue was first proved and described by Raman, and that is called Raman scattering. And this he published on 28 February 1928, for which he was being awarded Nobel Prize, as Sir told in the beginning. And he was also awarded Bharat Ratna for this. We celebrate this National Science Day. Vayam sarve asmin divas Rashtriya Vaigyanik Divas Rupena Sankirtayamaha, to commemorate this achievement by Sir C.V. Raman. Then the next slide I have taken from Flora and Fauna, water habits of flora. आधुनिक विज्ञाने xylem, phloem, air pockets इति लिखितमस्ति. महाभारतस्य शान्तिपर्वे इति लिखितमस्ति. वक्त्रे नोत्पलनालेन यथोर्ध्वं जलमाददेत् तथा पवनसंयुक्तः पदौ पिबति पादपः. Just as water may be drawn up by sucking the lotus petiole with the mouth, so also plants drink water with the help of air. So if different fields, everything is described. We know about microorganisms like bacteria and viruses. Mahabharatasya Shanti Parve Arjunah avarnayat सूक्ष्म योनिनी भूतानि तर्कगम्यानि कानिचित् पक्ष्मणोऽपि निपातेन येषां सयात सकन्द पर्ययः. There are many creatures that are so minute that their existence can only be inferred. The next example I have taken, the hot air balloon. तस्मिन् काले प्लास्टिकः रबरः नासीत्. अतः विविधाः फलानि पत्राणि धान्यानि रसं मेलयित्वा द्रवः करोति. शङ्खा शर्करा च चूर्णं कृत्वा तद् द्रवे मिश्रणं करोति. तत् लेपं एकवस्त्रे लिम्पति, तत् शुष्कं भवति. तत्पश्चात् तस्मिन् वस्त्रे उदानवायुः पूरयित्वा आकाशे उड्डानं करोति. In this shloka, method of preparing this cloth is described. Shikadrumaka dababhra bhayakshatvakshalaistribhihi त्रिफलोदयस्ततस्तत् वत्पाश्य युष्यैस्ततस्ततः संयम्य शर्करासूक्तिचूर्ण मिश्रितवारिणां सुरसं कुट्टनं कृत्वा वासांसि स्रवये स्तुतिः. रेशमी वस्त्र पर अंजीर, कटहल, आम, अक्ष, कदम, मीराबोलेन वृक्ष के 3 प्रकार और डाले इनके रस या सत्व के लेप किए जाते हैं. तत्पश्चात सागर तट पर मिलने वाले शंख आदि और शर्करा का घोल यानी द्रव सिरा बनाकर वस्त्र को भिगोया जाता है. फिर उसे सुखाया जाता है. फिर इसमें उदान वायु दैट इज हाइड्रोजन भरकर उड़ा जा सकता है. सो दिस वाज ऑलरेडी डिफाइंड इन अगस्त्य संहिता. Then something about ships, that in Yukti Kalpataru Nishapadayanoddeshe अस्य श्लोकः अस्ति. न सिन्धु गाद्यार्हति लोहबन्धं तल्लोहं कान्ते ह्रियते हि लौहं विपद्यते तेन जलेषु नौकाः गुणेन बन्धं निजगाद भोजः. Bhoja says that no iron should be used in joining the planks in the bottom of the ship. That is loha bandhanam. Then this exposes the ship to the influence of magnetic rocks in the sea, that talloha kantaihi rihate, and brings it within the magnetic field, causing it to sink. Vipadyate tena jaleshu nokaha. So this science was here it is seen that अस्मिन् श्लोके किं प्रतिहानं करोति इति दृश्यते. All the precautions that were taken while building the ships, it is being seen. अन्ते वयं सर्वे जानीमः संस्कृतसाहित्यम् अति समृद्धः अस्ति. बहवः जनाः एतत् चिन्तयति यत् सर्वे श्लोकाः धर्मसम्बन्धिताः सन्ति, परन्तु 5% धर्मसम्बन्धिताः सन्ति. अन्य 95% विविधक्षेत्राणां शास्त्राणां सकलज्ञानविज्ञानस्य विषयाणां रचना विद्यते. भारतीयगौरवस्य रक्षणाय संस्कृतस्य प्रसारः सर्वैरेव कर्तव्यः इति मम प्रार्थना. धन्यवादः. श्रूयते वा? अविनाश महोदय कृपया अनम्यूट कृत्वा वदतु. Sorry.
धन्यवाद पल्लवी भगिनी, अतीव उत्तम प्रकटीकरणं। पूरा भारते संस्कृतेनैव सर्वव्यवहारः प्रचलति स्म। संस्कृत एव विज्ञानस्य भाषा आसीत्। यः एतस्य वर्णनं पल्लवी भगिनी बहु सम्यक् रीत्या कृता। अथ अहं द्वौ युवकौ मुकुल माण्डपे मोहसिन बागवान च आह्वयामि। तौ आयुर्वेद विद्यालयस्य छात्रौ स्तः। तौ ऋतुचर्याः विषये अस्माकं ज्ञानप्रवादं करिष्यतः। मुकुल मोहसिन च। आम् आम्। स्क्रीन् दृश्यते वा? दृश्यते। दृश्यते महोदय। दृश्यते। नमो नमः सर्वेभ्यः। मम नाम मुकुलः। अहं द्वितीयवर्ष आयुर्वेदाचार्यस्य छात्रः अस्मि। अहं सुमतिबाई शाह आयुर्वेद महाविद्यालय हडपसर पुणे इति महाविद्यालये पठामि। नमस्ते महोदय, भवतः कैमरा अपि चालयतु कृपया। महोदय, my network here is not that strong, so I am not turning on my camera. अस्तु, प्रयत्नं करोतु। यदि श्रवणस्य क्लेशः भवेत् तर्हि ऑफ करोतु। Okay. दृश्यते वा? आम्, उत्तमम् अस्ति, श्रूयते अपि स्पष्टमेव। अग्रे गच्छतु। अस्तु। अद्य अहम् आयुर्वेदीय ऋतुचर्या इति विषये किञ्चित् वक्तुम् इच्छामि। आयुर्वेदस्य एकः सिद्धान्तः अस्ति, यत् पिण्डे तद् ब्रह्माण्डे। अर्थात यत् यत् शरीरे अस्ति तत् तत् लोके अस्ति च, यत् यत् लोके अस्ति तत् तत् शरीरे अपि अस्ति। अतः आयुर्वेदीय ऋतुचर्या इति विषयः अतीव महत्वपूर्णम् अस्ति। इदानीं ऋतुचर्या शब्दस्य अर्थः किम्? ऋतु इत्युक्ते द्वौ मासौ, चर्या इत्युक्ते आचरणः, आहारः, विहारश्च। ऋतुचर्या इति शब्दस्य व्याख्या अस्ति ऋतुविशेषवशाश्च आहार विहार सेवान् प्रतिपादनार्थं ऋतुचर्यायाः। हेमंत ऋतुचर्या। हेमन्ते बलिनः शीतसंरोधात् प्रबलः अनलः अल्प इंधनः भवति। अतः अस्मिन् हिमे स्वादु अम्ल लवणरसान् सेवेत्। एतर्हि निशानां दैर्घ्यात् प्रातरैव बुभुक्षितः भवति, तथा उक्तं दिनचर्यां संभाव्य अनुवातघ्न तैलैः अभ्यङ्गं मूर्ध्नि तैलं च शीलयेत्। युक्त्या अर्ककिरणान् स्वेदं पादत्राणं च सर्वदा भजेत्। शिशिर ऋतुचर्या। शिशिरे अपि अयम् एव विधिः विशेषतः कार्यः, तदा हि अधिकं शीतम् आदानकालजं रौक्षं च भवति। वसंत ऋतुचर्या। सम्प्रति ऋतुः वसन्तः ऋतु एव अस्ति। शिशिरे हि शीतः कफः वसन्तेः सूर्यांशु तपितः अग्निं हत्वा रोगान् कुरुते। अतः तं तीक्ष्णैः वमन नस्याद्यैः लघुरुक्षैश्च भोजनैः त्वरया जयेत्। गुरुशीत दिवास्वप्न स्निग्धाम्ल मधुरान् त्यजेत्। ग्रीष्म ऋतुचर्या। ग्रीष्मे अति तीक्ष्णांशु यत् संक्षिप्ति इव तस्मात् श्लेष्मा प्रत्ययं क्षीयते, तेन वायुः च वर्धते। अतः अस्मिन् पटु कटु अम्ल व्यायाम अर्ककारान् त्यजेत्। मधुरम एव लघु स्निग्ध हिमं द्रवम अन्नं भजेत्। सुशीतं तोयं सिक्तांग सशर्करान् संयुक्तं लियात्।
नवमृदभाजने स्थितं मोच चोच दलैः युक्तं साम्लं मृन्मय शुक्तिभिः पाञ्चसारपानकं पिबेत्। वर्षा ऋतुचर्या वर्षासु शुद्धः तनुः आस्थापनं भजेत्। जीर्णं धान्यं कृतान् रसान् जाङ्गलं पिशितं युषान् चिरन्तनं मध्वारिष्टं भेजत्। शरद ऋतुचर्या वर्षा शीतोचितांगानां शरदि सहसैवार्क रश्मिभिः तप्तां वृष्टौ संचितं पित्तं कुप्यति। तज्जयाय तिक्तं घृतं विरेकः रक्तमोक्षणं च विधेयम्। चर्काचार्येण उक्तम् आयुर्वेदस्य प्रयोजनम् एव स्वस्थस्य स्वास्थ्य रक्षणम् अस्ति। धन्यवादः। धन्यवादः। ऋतुचर्यायाः अतीव साधु विवेचनं कृतं युवाभ्याम्। आयुर्वेद अनुसरेण आचरणेन निश्चयेन स्वास्थ्यं सम्यक् एव भविष्यति। इदानीम् अहम् अल्पा भगिनी विद्या भगिनी च भगिन्यौ आह्वयामि। ते खगोलशास्त्र विषये बोधयतः। नमो नमः। श्रूयते वा? श्रूयते। एकनिमिषम् स्क्रीन् शेर् करोमि। नमो नमः सर्वेभ्यः। मम नाम विद्या, मम सख्याः नाम अल्पा। अद्य वयं खगोलशास्त्रे संस्कृतस्य महत्त्वं कियत् अस्ति इति वार्तालापं रूपेण प्रेषयिष्यामः। मैं और अल्पा भगिनी आज एक संस्कृत वार्तालाप द्वारा चित्र वर्णन करने वाले हैं। इस प्रस्तुति में आपको जंतर मंतर जयपुर का एक झलक मिलेगा। जंतर मंतर में जो यंत्र हैं वो सभी संस्कृत ग्रंथों के आधारित राजा जयसिंह ने स्थापन किए थे। हमारा वार्तालाप संस्कृत में होगा। वयम् आरंभं कुर्मः। भगिनी, बहोः कालात् त्वं पश्यामि, बहु सन्तोषम्। किमर्थं जयपुर आगच्छति? कार्यालयस्य विषये आगच्छति वा? भगिनी, कार्यालयस्य विषये न, अहं जंतर मंतरं दर्शनार्थम् आगच्छामि। एतत् स्थलस्य गुरुत्वम् अहं बहु पुस्तके पठितवती। संस्कृतलेखने बहवः खगोलशास्त्रस्य ग्रन्थानि सन्ति। आर्यभट्टीयं, सिद्धान्तशिरोमणि, बृहत्संहिता, सूर्यसिद्धान्ता, ब्रह्मस्फुटसिद्धान्ता इत्यादि। एतानां ग्रन्थानाम् अनुरूपेण 18 शताब्दे महाराजा जयसिंह जंतर मंतरं स्थापितवान्। आम्, जंतर मंतर न केवलं खगोलशास्त्रस्य यन्त्राय प्रसिद्धं भवति, परन्तु निर्माणशिल्पाय अपि। जंतर मंतरे विविधाः यन्त्राणि सन्ति इति मया श्रुतं। सम्राट् यन्त्र, रामयन्त्र, चक्रयन्त्र इत्यादीनि। अस्तु, अहम् अपि जंतर मंतरं दर्शितुं गच्छामि। अस्तु, मम समीपे जंतर मंतरस्य प्रवेशपत्राणि सन्ति। वयं जंतर मंतरं परितः गन्तुं शक्नुमः। भगिनी, अत्र पश्यतु, बहु विशाल अस्ति खलु? आम् भगिनी, एतत् सम्राट् यन्त्र अस्ति। एतत् यन्त्र समयस्य सरलेन रूपेण आकलनं कर्तुं शक्नोति। एतत् यन्त्रं तथा सूर्यघटिका समानम् एव। द्वयोः मध्ये भेदः नास्ति। एतत् यन्त्रस्य समयस्य गणना अतीव सम्यक् अस्ति। इदं पूर्व एतत् सम्यक् समयस्य गणना न निष्पादिता। भगिनी, तत्र पश्यतु, यन्त्रस्य तलं श्वेतशैलमयं दृश्यते। आम् भगिनी, जयप्रकाशयन्त्रः अस्ति। एतत् यन्त्रे वयं सम्पुटद्वयम् अस्ति। सम्पुटः श्वेतशैलमय अस्ति। तस्य उपरितले प्रोलेखनानि सन्ति। आकाशस्य प्रतिलोमबिम्बः
सम्पुटे पतति। परिचयाः गत्याः आधारेण वयं खगोलीय वस्तूनाम् ऊर्ध्वस्थिति यथार्थस्थिति च ज्ञातुं शक्नुमः। भगिनी, देवरामस्य नामे अपि यन्त्रम् अस्ति वा? भगिनी, सत्यं, रामयन्त्रे अपि अस्ति। एतद् यन्त्रम् अति आकर्षकः अस्ति। एतस्य यन्त्रस्य उपयोग खगोलीयपिण्डस्य उन्तांश दिङ्गांश च मापनाय करोति। एतस्य यन्त्रस्य आकारः वर्तुलाकार दण्डं सदृशम् अस्ति। आङ्ग्लभाषायां कम्पास् नाम्ना वस्तु अस्ति भगिनी। तत्र यन्त्र अत्र अस्ति वा? आं भगिनी, तत्र पश्यतु, दिशायन्त्रं कॉम्पस्। एतत् यन्त्रस्य प्रति वयं दिशानां ज्ञानं प्राप्तुं शक्नुमः। एतत् यन्त्रं रक्तवर्णशिलाया निर्मिता अस्ति। यन्त्रस्य केन्द्रेण 4 आयतसमलम्ब निर्माणानि एकैकदिशा आगच्छन्ति। अहम् आकाशे नक्षत्राणि द्रष्टुं बहु रोचते, परन्तु विशेषतः ध्रुवनक्षत्रम् आकाशे कुत्र पश्यामः इति अहं न जानामि। भगिनी, दिशायन्त्रस्य सहायेन यदि उत्तरदिशि पश्यति तत्र ध्रुवनक्षत्रं द्रष्टुं शक्नुमः। परन्तु चिन्ता मास्तु, जन्तर् मन्तरे ध्रुवदर्शकयन्त्र अपि अस्ति। एतत् यन्त्रं सर्वासु यन्त्रेषु अतीव सरलः अस्ति। यथा नाम तथा एतस्य यन्त्रस्य उपयोगेन वयं सर्वे ध्रुवनक्षत्रस्य आकाशे स्थितिं जानीं शक्नुमः। एतायाः पट्टिकायाः उपरितल उत्तरदिशायां स्थिति ध्रुवनक्षत्रं दर्शयितुं। भगिनी, भवती राशिगृहम् इत्यादीनि विषये रुचि अस्ति वा? मम रुचि राशिषु अधिकं नास्ति, परन्तु यदि कोऽपि ज्ञातुम् इच्छति चेत् जन्तर् मन्तरे राशिवलययन्त्रम् अस्ति। राशिवलययन्त्रे 12 यन्त्राणां सन्ति। प्रत्येक यन्त्रम् एकैकराशिये निमित्तः अस्ति। तत् राशौ ग्रहस्य नक्षत्रस्य च अद्यतनीयस्थितिं सूचयन्ति। निर्माणस्य विशिष्टता जनान् परमविस्मितं कुर्वन्ति। सकलयन्त्राणि समान दृश्यन्ति, परन्तु भिन्नं सन्ति। भगिनी, अद्य अति उष्णः भवति। अहं चिन्तयामि जन्तर् मन्तरस्य शेषभागं वयम् अनन्तरं पश्यामः। आं भगिनी, उत्तमः कल्पः। इदानीं वयं तक्रं पिबामः, अनन्तरं संस्कृतकुटुम्बेन सह पुनः आगमिष्यामः। धन्यवादः। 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 भगिन्योः अपहरणं समीचीनम् अस्ति। ते अस्माकं जयपुर नगरं स्थितस्य जन्तर् मन्तरस्य सम्यक् दर्शनं कृतवत्यो। यदि कश्चन जयपुर नगरं पर्यटनार्थं गन्तुम् इच्छति चेत् भगिन्यौ सम्पर्कं करोतु। ते सम्यक् रीत्या मार्गदर्शनं करिष्यतः। अधुना वत्सला दोराईराजन् भगिनीम् आह्वयामि। डिजिटल पेमेंट विषये विस्तारेण विवरणानि उपनयिष्यन्ति। वत्सला भगिनी। नमो नमः, सर्वेभ्यः नमो नमः। अहं किञ्चित् दर्शयितुम् इच्छामि। सर्वेभ्यः नमो नमः। मम नाम वत्सला। नूतना अस्मि अस्मिन् हडप्सर् गणे। व्याकरणरीत्या संस्कृतं पूर्वं पठितमेव, परन्तु सम्भाषणकौशलं न्यूनम् अस्ति। इतोपि अभ्यासं करिष्यामि च। अतः दोषाः भविष्यन्ति, कृपया क्षम्यताम्। अपि च माम् अवश्यं सूचयन्तु, परिष्कारं करिष्यामि। अद्यतनदिवसस्य शीर्षकमपि एवम् अस्ति। अस्माकं गणे वित्तकोशात् सेवानिवृत्ताः बहवः सन्ति।
यदि विषये अपि दोषः अस्ति तर्हि अपि मां क्षम्यताम्, अपि च दोषान् मां सूचयन्तु। अस्तु, अद्यतनदिवसस्य कार्यक्रमः राष्ट्रीयविज्ञानदिनम् इति अस्माकं भारतस्य सर्वकारेण आचर्यते। तत्र विज्ञानम् इति विषयस्य अधः तन्त्रज्ञानम् इति शीर्षकमपि स्वीकृतम् अस्ति। तत्रापि सङ्गणकतन्त्रज्ञानं, साफ्ट्वेर् कंप्यूटर् टेक्नालजी, सङ्गणकतन्त्रज्ञानम् अपि एतस्य बृहतः छत्रस्य अधः एव आगच्छति। अतः अहम् एतं विषयं स्वीकृत्य संस्कृतमाध्यमेन तन्त्रज्ञान तन्त्रांश सम्बद्धे विषये इमां लघुप्रस्तुतिं कर्तुं प्रयत्नं करोमि। उद्देश्यं सरलम् अस्ति। कारणमस्ति, ये संस्कृतं सम्यक् जानन्ति ते तन्त्रांशविषये तावत् न जानन्ति, अपि च ये तन्त्रांशविषयान् सम्यक् जानन्ति ते संस्कृतं नैव जानन्ति एव। एषः एकलोकः, सः एषः एकः लोकः। एतयोः द्वयोः मध्ये सेतुः इव भवितुं प्रयत्नं करोति एषा प्रस्तुतिः। अस्तु, अद्यतन विषयं प्रति आगच्छामः। अद्यतन विषयम् अस्ति UPI इति, यूनिफाइड पेमेंट्स इंटरफेस। तस्य संस्कृते अहं वदामि संघटित वित्तधन माध्यमम् इति। आधुनिकजीवनं तु अस्मिन् काले, अस्मिन् युगे सर्वः व्यापारमयः अस्ति। धन आदान प्रदानस्य महत्त्वं तु अत्यधिकम् अस्ति। अपि च यदा वयं चिन्तयामः धनं दातव्यम् अथवा स्वीकर्तव्यं, स्वाभाविकतया रोकधनविषये एव चिन्तयामः। रोकधनम् इत्यर्थे करेन्सी अथवा कैश। परन्तु वस्तुतः वास्तविकस्थितिः अस्ति, गत 10 वर्षेषु व्यवहारे व्यापारे च रोकधनस्य प्रयोगं न्यूनीकरणं जातम्। अपि च अंकीयमाध्यमेन, अंकीयमाध्यम इत्यर्थे डिजिटल मीडियम, अंकीयमाध्यमेन धनप्रेषणस्य वर्धनं जातम् अस्ति। तत्र अपि यदा वयं धनं प्रेषितुम् इच्छामः, आवश्यकमस्ति यं धनं प्रेषयितुम् इच्छामः तस्य विवरणानि आवश्यकानि सन्ति। तस्मात् गृहीत्वा स्थापयितव्यं, तदनन्तरं प्रेषयितव्यम्। एवं अस्ति। वित्तकोशनिर्देशान् परस्परं प्रेषयित्वा व्यापारकार्येषु प्रवृत्ताः अभवन् जनाः। परन्तु तत्र 2016 वर्षे NPCI, नेशनल पेमेंट्स कॉर्पोरेशन ऑफ इंडिया इति संस्था अस्ति, भारत राष्ट्रीय वित्तधन निगमः। तत्र तेन प्रवर्तिता व्यवस्था एका अस्ति, तदेव सा एव UPI, यूनिफाइड पेमेंट इंटरफेस इति वदन्ति। तस्य वैशिष्ट्यं किम् अस्ति चेत् तत्क्षण धनविनिमयं भवितुं शक्नोति। यथा वयं करेन्सी कैश दत्वा वस्तून् क्रीणामः, तावदेव डिजिटल माध्यमेन धनं दातुं शक्नुमः। परन्तु अस्य अर्थः कः, धनविनिमयं तत्क्षणं किमर्थं भवितव्यम्, अपि च अस्य प्रयोजनं किम् इति अवगमनाय चर्चा आवश्यकी अस्ति। तत् चर्चा अस्ति अंकीय माध्यमेन धनप्रेषणं, डिजिटल पेमेंट्स। एतद् विषये अस्य महत्त्वस्य बोधः अत्र अति आवश्यकः अस्ति। बेनिफिट्स ऑफ गोइंग कैशलेस इति शीर्षके आंग्लभाषायाम् अन्तर्जाले बहवः लेखाः सन्ति। वयं गूगल माध्यमेन पठितुं शक्नुमः। परन्तु अत्र केवलं मुख्य बिन्दून् संक्षिप्त रूपेण वदामि। प्रथमः लाभः अस्ति, संस्थाः, लघुसंस्थाः, बृहत् संस्थाः, सर्वे अपि संस्थाः, सर्वकाराः च स्व अकौंट बुक्स, लेखापुस्तक परिशीलने इतोपि समर्थाः भवितुं शक्नुवन्ति, एफिशिएंट भवितुं शक्नुवन्ति।
अन्यः लाभः अस्ति रोकधनम् अस्ति चेत् तस्य चौर्यं वञ्चनम् इत्यादि अपराधानां शङ्का भयः अपि अस्ति। तत्र चौर्य वञ्चने इत्यादि अपराधानां न्यूनः भवति। अन्यद् विषयमस्ति नाणकं धनपत्रं कायिन्स् एंड करेन्सी नोट्स। नाणकानां धनपत्राणां च मुद्रणाय मूल्यम् अस्ति। सर्वकारस्य मुद्रणमूल्यं न्यूनं भवति डिजिटल पेमेंट्स माध्यमेन। उपर्युक्त बिन्दवः तु लोकप्रसिद्धाः सन्ति, बहुवार चर्चान्तर्गताः अपि सन्ति, परन्तु सामान्य व्यवहारिक जीवने अपि सौकर्यम् एकम् अस्ति यत् वयं चेंज इति वदामः। यदा अधिकं धनं ददामः डिफरेंस यत् अस्ति पुनः स्वीकुर्मः तत् चेंज इति वदामः। तत्तु महती समस्या अस्ति, परन्तु तद् अस्माकं व्यक्तिगतस्य एकस्य जनस्य समस्या न अस्ति। तस्य विषये रिजर्व बैंक ऑफ इंडिया अपि अत्यंत दीर्घं संशोधनं क्रियते रिजर्व बैंक वित्तकोशेन। तदेव एकस्मिन् वर्षेण वर्षं प्रतिवर्षं मुद्रपरिचलन विषये अत्यंत सूक्ष्मरूपेण संशोधनं भवति। तद् आधृत्य अपि आर्थिक नीतिनिर्णयाः अपि क्रियन्ते तेन। अतः कथितुं विषयमस्ति यत् अस्य परिवर्तस्य समस्या तु डिजिटल माध्यमेन अंकीय माध्यमेन तु गता एव इति वयं अवगन्तुं शक्नुमः। परन्तु वक्तुम् एतत् सर्वम् अतीव सुन्दरं भासते, अतीव शोभते च, परन्तु व्यवहारिक जीवने तस्य परिपालनं कथं करणीयम् इति यदा चिन्तयामः तथा तु यथा अहं पूर्वम् उक्तवती, पूर्वं किम् अभवत्, यदि डिजिटल माध्यमेन धनं प्रेषणीयं चेत् लेखा अकाउंट डिटेल्स लेखा विवरणानि आवश्यकानि। तस्य विषये अतः तत्र विघ्नानि सन्ति, विघ्नपूर्णम् अस्ति तद्। तत्र च यदा विवरणानि प्राप्तानि सन्ति अपि प्रथमं संकेतं प्राप्त्वा तस्य पञ्जीकरणम् अस्माकं अकाउंट मध्ये करणीयं। तदनन्तरं सकृदेव तथापि सकृदेव धनं प्रेषणं न शक्यम्। अस्माकं सुरक्षा निमित्तं वित्तकोशाः विविधान् नियमान् स्थापयन्ति। अपि च तत्र एकरूपता न अस्ति। एकः वित्तकोशः एकः नियमः स्थापयति, एकस्मिन् दिने एतावत् रूप्यकाणि एव प्रेषितुं शक्नुमः, अथवा पञ्जीकरणं कृत्वा अर्धघण्टावकाशं धनं प्रेषयितुं न शक्नुमः। इतोपि बहवः नियमाः सन्ति, तत्र एकरूपता न अस्ति। अतः तत्र तत् एक्सपीरियन्स इज नॉट स्मूथ यदा वयं डिजिटल पेमेंट्स कर्तुं प्रयत्नं कुर्मः। अतः एतत् विषयं निवारयितुम् एव सर्वे बहवः वित्तकोशाः एकत्रीभूत्वा भारत राष्ट्रीय वित्तधन निगमः इति संस्था संस्थापिता। तदेव NPCI इति। तत्र सर्वे लीडिंग बैंक्स आर द फाउंडर्स ऑफ दैट ऑर्गनाइजेशन। अस्य निगमस्य प्रसिद्ध संस्थापकाः प्रसिद्धाः वित्तकोशाः एव। अधुना अस्य UPI इति यदस्ति तस्य सौकर्यस्य मुख्य बिन्दून् मुख्य अंशान् च विवृणोमि अधुना। प्रथमम् अस्ति बहूनां वित्तकोशानां एकस्मिन् तन्त्रांशे एकत्रीकरणं कर्तुं शक्यते। तदनन्तरं लेखानाम् उपयोगसौकर्यवर्धनम् अपि भवति। अपि च तत्क्षणं धनप्रेषणसुविधा तदपि अहर्निशं कर्तुं शक्नुमः। नेट् बैंकिंग यदा कुर्मः तत्र रात्रिः 11 वादनात्
प्रभाते 6 वादनपर्यन्तं धनं प्रेषयितुं न शक्नुमः तत् सर्वम् अत्र निवारितमस्ति तत्क्षणम् अहर्निशं धनं प्रेषयितुं शक्नुमः अपि च ग्राहकाणां कृते अमूर्त क्षम्यताम् यथा वयं ईमेल स्थापयामः ईमेल आईडी @gmail.com इति एवं रूपेण वित्तकोशस्य अपि एकं संकेतं स्थापयितुं शक्नुमः तेन यदा डिटेल्स अकाउंट डिटेल्स प्रेषितव्यं पूर्णविवरणं प्रेषयितुम् अवश्यं नास्ति एतद् एकं वाक्यं यदि वयं प्रेषयामः सर्वं तेन सह गच्छति तद् अमूर्तलेखा इति वदन्ति अमूर्तलेखा संकेतः इति अपि च परिवर्तस्य चिन्ता तु गता एव अन्यदस्ति यदा वयम् आपणे गच्छामः तत्र कूटशलाका दट् इस् बार्कोड् सुविधा भवति अपि च यूटिलिटी पेमेंट्स् दूरवाणी टेलिफोन बिल दूरवाणी देयकं विद्युत् देयकम् इत्यादीनाम् अपि तन्त्रांश अस्माकं दूरवाण्या एव वयं धनं प्रेषयितुं शक्नुमः एतानि वैशिष्ट्यानि सन्ति अधुना पश्यामः कथम् उपयोक्तव्यम् इति प्रश्नः आगच्छति तत्र बहवः तन्त्रांशाः सन्ति प्रसिद्धाः ये सन्ति तेषां नामानि अहं वदामि प्रथमम् अस्ति भीम् इति एक तन्त्रांशः अस्ति भारत सर्वकारेण एव कृतम् अस्ति तद् भारत इंटरफेस फॉर मनी इति तद्विहाय अन्यत् अस्ति गूगल पे इति अस्ति फोन पे इति अस्ति पेटीएम इति अस्ति एते तन्त्रांशाः तु वित्तकोश अनधीनाः दे आर इंडिपेंडेंट एप्स तन्त्रांशेन सह बहवः वित्तकोशलेखाः वयं योजयितुं शक्नुमः एतान् विहाय वित्तकोशानां स्वतन्त्रांशाः अपि सन्ति अतः प्रथमं किं करणीयं चेत् एतादृश यूपीआई तन्त्रांशः दूरवाण्यां स्थापयितव्यं स्थापयित्वा अस्माकं वित्तकोशलेखां तन्त्रांशेन सह योजनीया परन्तु योजनीया इत्यर्थे तत्र भीताः न भवेयुः सर्वे अस्माकम् अनुमतिं विना धनं लेखायाः बहिः न निर्गच्छति तस्य उदाहरणमपि दर्शयामि अधुना योजयित्वा यदा यत्र यत्र वयम् उपयोगं कर्तुम् इच्छामः तत्र कर्तुं शक्नुमः तस्य विषये शीघ्रम् एकं दर्शयामि उदाहरणं पश्यतु चिन्तयतु बीबी डेली इति तन्त्रांशः अस्ति तत्र दुग्धं क्रेतुं शक्नुमः तत्र अहं उदाहरणाय चिन्तयतु अहं 1000 रूप्यकाणि स्थापयितुम् इच्छामि तत्र यूपीआई इति चिनोमि अत्र कृत्वा एवं आगच्छति अत्र पूर्वं किं कुर्मः क्रेडिट कार्ड डिटेल्स सर्वं नंबर नेम एक्सपायरी डेट सीवीवी नंबर इति बहवः विषयाः स्थापयित्वा एव अग्रे गन्तुं शक्नुमः परन्तु यदि वयं यूपीआई इति चिनुमः तत्र एवं दर्शयति अत्र अहं वत्सला @ICICI एतत् मम शॉर्ट आईडी अस्ति मम वित्तकोशस्य नाम एवं मया स्थापितमस्ति तदत्र यदा अहं टङ्कणं करोमि तदनन्तरं एवं दर्शयति तत्क्षणे एव किं भवति मम वित्तकोशस्य तन्त्रांशः अस्ति किल ICICI बैंकस्य तन्त्रांशः तत्र एवं दर्शयति एतद् बीबी डेली अस्ति सः धनं वाञ्छति भवान् स्वीकरोति वा अथवा न वा इति पृच्छति अत्र वयं अत्र अस्ति अत्र यथा अहं पूर्वम् अकथयम् अत्र अस्माकम् अनुमतिं विना धनं न गच्छति कोशात्
न निर्गच्छति। अत्र वयम् accept इति दातुं शक्नुमः अथवा reject इति यदा by mistake यदि कृतं तत् अत्र अपि reject वयं कुर्मः चेत् धनं न गच्छति। अपि च accept कृत्वा अपि पुनः एकवारं पृच्छति तन्त्रांशः do you really want to send the money इति पुनः submit यदि वयं चिनुमः तदा एव धनं गच्छति अथवा धनं न गच्छति। एतादृशरूपेण वयं UPI इत्यस्य उपयोगं कर्तुं शक्नुमः। आपणे अपि सर्वेषु आपणेषु अधुना तु एतत् स्थापयन्ति बार्कोड् तत् चित्रग्राहक माध्यमेन तत् दर्शयित्वा वयं धनं प्रेषयितुं शक्नुमः। अस्तु एतानि तु इतोपि सर्वं अड्वाण्टेजेस् सौकर्याणि इति अहं वदामि, परन्तु तत् पूर्ण दृश्यं न अस्ति। समस्याः अपि सन्ति, अपायाः अपि सन्ति, एतदपि अवगन्तव्यम् आवश्यकम् अस्ति। उदाहरणाय दूरवाणी यन्त्रस्य अधीनत्वं, यदि दूरवाणी सम्यक् न चलति तर्हि समस्या भवति। अपि च यदि दूरवाणी यन्त्रं हृतं चेत् किं भवति? इफ् इट् इस् स्टोलन्, योर् मोबैल् इस् स्टोलन्, योर् अकौण्ट् इस् कनेक्टेड् टु योर् फोन्, देन् वाट् हेपन्स्? तत्रापि तन्त्रांशः क्षम्यताम् हृतं चेत् तत्रापि तन्त्रांशः साफ्ट्वेर् दे गिव् अस् एन् आप्शन्। तस्य कृते एकं चित्रम् अस्ति, पश्यतु। एवं रूपेण गूगल पे मध्ये एवं अस्ति, पिन् इति अस्ति। अतः तत् पिन् अवश्यं स्थापयितव्यं। पिन् यदि वयं न दास्यामः तर्हि तद् तन्त्रांशः उद्घाटितम् एव न भवति, तेन अस्माकं बैंक अकाउंट सुरक्षितं भवति। एवं रूपेण सॉफ्टवेयर्स ऑप्शन्स फीचर्स अंशाः यच्छन्ति, तेन we can protect ourselves against even if your mobile is stolen. अपि च अन्तर्जाल सम्पर्कः खण्डितः चेत् किं करणीयम्? एतत्तु महती समस्या अस्ति। यदा वयम् आपणे स्थित्वा धनं प्रेषयितुम् इच्छामः तस्मिन् समये एव अन्तर्जालसम्पर्कः गच्छति। अपि च यदि धनप्रेषणम् आरम्भम् अभवत् तस्मिन् समये खण्डितः चेत् किं भवति? एतादृश समस्याः सन्ति। अतः अस्यां व्यवस्थायां पूर्णरूपेण विश्वासः स्थापितुं न शक्यते, परन्तु तर्हि अपि सौकर्याणि सन्ति। अपि च 75% of the times एतद् सम्यक् चलति, तस्य लाभाः अपि सन्ति। अतः एतद् यदा the more we use it, यदा वयं अधिकाधिकजनाः यदि उपयोगं कुर्वन्ति तदा एव अस्य समस्यानां प्रकाशनं भवति। तदा NPCI द्वारा ते समस्याः निवारिताः भविष्यन्ति। अतः अवश्यं उपयोगं कर्तुं प्रयत्नं करणीयम् इति मम मतः अस्ति। एतद् अस्ति मम प्रस्तुतिः। धन्यवादः। अहं तु पूर्वं तु मम भाषणकौशलं अतीव न्यूनम् अभवत्। मम मार्गदर्शकः कुमार बागेवडी मठः महोदयः अस्ति। सः राष्ट्रीय विश्वविद्यालये अहं एकं कोर्स् पठामि। तत्र बहवः भाषणरीत्या कथं वयं औन्नत्यं प्राप्तुं शक्नुमः इति रीत्या चिन्तयित्वा बहवः एक्टिविटीस् दास्यन्ति। तेन एव अहम् एतत् सर्वं यत् किमपि अहम् अधुना संस्कृतेन एवं एतावत् वदामि तद् मम आचार्यस्य अपि यदि अस्मिन् विषये UPI विषये भवन्तः सुविनिश्चिताः कन्विन्स्ड् सन्ति
तर्हि मम आक्षेपः न अस्ति, मम वित्तकोशसङ्केतः अत्र अस्ति, धनं प्रेषयितुं शक्नुवन्ति। विनोदाय वदामि, परन्तु तत् तावत् सुलभम् अस्ति। नूतन न्यू एरा रिक्वयर्स न्यू टूल्स एंड टेक्निक्स, अतः एतद् नूतनम् अस्ति। अपि च अस्माकं देशे प्रथमवारम् एवं भवति इति गौरवस्य विषयः अस्ति। सिङ्गपूर् देशे NPCI सम्पर्कं कृत्वा सिङ्गपूर् देशे अपि एवं करणीयम् इति ते प्रस्तावं कृतवन्तः इति समाचारपत्रे अहं पठितवती। अतः भारते एतत् रीत्या व्यवस्था सम्पादिता अस्ति इति विषयः अस्माकं गौरवस्य विषयः अस्ति इति उक्त्वा अहं समापयामि। धन्यवादाः। अवसरं प्रदानाय अपि मम कृतज्ञतां व्याहरामि। जयतु संस्कृतं, जयतु भारतम्। धन्यवादः। धन्यवादः वत्सला भगिनी। वत्सला भगिन्याः एता प्रस्तुति श्लाघनीय एव। क्षम्यतां महोदय, कृपया अनम्यूट करोतु, प्रमादेन कृतवती। धन्यवादः वत्सला भगिनी। वत्सला भगिन्याः एतः प्रस्तुति श्लाघनीय एव। नूतनं तन्त्रज्ञानं सरलसंस्कृतेन बोधवती सा। सम्प्रति एतस्य अंकीय प्रदानस्य तत्त्वज्ञानस्य उपयोगः अनिवार्यः भवति। इदानीं प्रमोदिनी पालेकर भगिनीम् आह्वयामि। वयं सर्वे जानन्ति सम्प्रति करोना संकटम् अस्माकं जीवने परिवर्तनं कुर्वन् अस्ति। एतत् संकटं संस्कृत भाषायाः कीदृशी अभिपृच्छति अस्मिन् विषये अग्रिम प्रस्तुति। प्रमोदिनी पालेकर भगिनी। नमो नमः महोदय। अहं प्रमोदिनी वदामि। संस्कृतकाले अहं संस्कृत कौतुकं वदामि। In this Corona time, how Sanskrit was helpful, I'll tell you, and how Sanskrit helped also, and how much Sanskrit Bhasha is important. That also I'll tell you. In one family, they were not interested in Bhagavad Gita at all. I requested them, but they were not. But still, I requested them, but they agreed. The Mataji, the lady in the house, she agreed. She agreed to read the Bhagavad Gita slokas, and that family was affected by Corona, but her husband was not reading a single sloka. But after convincing her, she was repeating the slokas, 32 slokas, one sloka 5 times, means 32 into 5 times, and she was doing 3 times per day, in a day, morning, afternoon, and evening. So she was trying to by heart. So every day she was trying by hearting one sloka. And in this way, in a month, she by hearted 32 slokas. Means one day with 32 slokas. Yeah, one sloka per day. And after this, they got the Corona in the family. Both of them, husband and wife, they were affected with the Corona. And this Mataji, she also got the fever, but she was not affected that much. And in 5 days, that Corona went off. But her husband, he is 67, and but he got the Corona, but he was admitted in the hospital, and then the Corona, then the
plasma transformation also was done, and it was a big help. But this Mataji, she was 62 and she was a diabetic, but nothing happened to her. And on top, she was praying that her husband should get cured. So I can, she was all the slokas. One of the sloka I can say you, Jalma Karmacha me divyam, eveti tatvata tyaktadeham punarjalma naiti mameti saharjanam. Like just more important slokas, like she was by hearting, and she was not at all affected by this corona disease. So I can request everybody to just have one sloka at least per one day, per one day, chanting the slokas, so that we will be aware of this corona, and the no corona disease will come near to us. What I want to say is that the Sanskrit language, it increases the immune system of our lungs, and this is what exactly the corona wants, means just to defeat this corona. This is what exactly we want. And so I request everybody to chant this slokas. And that's all, Modaya. Thank you. Yeah, and in धन्यवाद. this way, yes, Mahodaya. And in this way, most of the people who are near to me, they got the interest in by hearting this slokas. Yes, Mahodaya. Namo Namah, Mahodaya. धन्यवाद. धन्यवाद भगिनी. बहु सम्यक् विचार प्रदर्शनं. संकट काले अपि कथं संस्कृत भाषा नकारात्मक परिस्थितिं परिवर्तनं कृत्वा सकारात्मक कर्तुं शक्नुमः इति भगिनी सम्यक् रीत्या प्रदर्शयति. आचार्य माधव गोरे महोदय प्रस्तुति कर्तुम् इच्छति. समय अस्ति? अस्ति महोदय. सो अहम् अधुना अहं माधव गोरे महोदय आह्वयामि. सः गणितविषये कश्चन श्लोकः प्रदर्शयति. माधव गोरे महोदय. धन्यवाद महोदय. नमो नमः सर्वेभ्यः. प्रथमं मम स्क्रीन् सहयोगं करोमि. दृश्यते वा? आम्. अहं विज्ञानविषये विज्ञानगणितं च विषये दशः श्लोकान् प्रस्तुतं करोमि. गतसप्ताहे अहम् अकरोत्. प्रथमं श्लोकः यथा शिखा मयूराणां नागानां मनयुः यथा तद्वत् वेदाङ्गशास्त्राणां गणितं मूर्धनि संस्थितम्. वेदांग ज्योतिष गणितस्य वर्णयन् कथयति यथा मयूराणां शिखायाः स्थानं समुन्नतम् अस्ति, एवं नागानां तेषां मनयोः समुन्नतं स्थाने अस्ति, तद्वत् एव वेदाङ्गशास्त्राणां गणितं समुन्नतं स्थाने संस्थितम् अस्ति. एतत् गणितस्य महतिम् अस्ति. द्वितीय कारणाभावात् कार्याभावः न तु कार्याभावात् कारणाभावः. वैशेषिकादर्शनम् इति कथयति एष एकः पदार्थविज्ञानस्य तर्कित अवधारणा अस्ति
तस्मिन् आचार्य प्रतिपादयति यदि कारण नास्ति तर्हि प्रभावः उत्पन्नः न भवति, किन्तु यदि प्रभावः न दर्शयति तर्हि कारणस्य अनुपस्थितिः न अनुमन्यते। यतः तत्र कारणः अपर्याप्तं शक्तं भवेत्। अतः if somebody is pushing a bus and bus doesn't move, if bus moves कारण है और बस भी भाव भी है, लेकिन अगर बच्चा बस को धक्का मार रहा है और बस मूव नहीं हो रही है तो बच्चे ने कुछ नहीं किया, ऐसे नहीं हो सकता। If no force is applied, then no effect. But if no effect is seen, that does not mean that there was no force. न्यूटन महाभागे तदनन्तरं षड्दशशतकम् अधिकं द्विसप्ततिं वर्षे न्यूटन महाभाग तं लॉ ऑफ इनर्शिया तथा फर्स्ट लॉ ऑफ मोशन प्रकाशितम्। तृतीय श्लोक चतुराधिकं शतमण्टगुणं त्रिपण्टिस्तथा सहस्राणां अयुतत्रय विन्कम्बस्यातोः वृत्तपरिणामः इति आर्यभट्टीयम्। मण्डलस्य व्यासपरिधौ मध्ये कथं सम्बन्धः भवति इति आर्यभट्टे प्रस्तावितम् इति वर्तते। यदि 20,000 व्यास अस्ति तर्हि तस्य मण्डलस्य परिधिः 100 अधिकं 4 गुणम् 8 अधिकं 62,000 इति 62832। अतः पाई 62832 divided by 20,000 equal to 31516 इति पाय भवति। तदनन्तरम् ईसा वर्षे 17,000 अधिकं 37 मध्ये पश्चिमात्य वैज्ञानिकम् एतत् परिणामम् अगणयत्। चतुर्थः छादयति शशि सूर्यं शशिनं महति भूच्छाया इति अपि आर्यभट्ट्यम्। सूर्यग्रहणेन समये चंद्र सूर्यं छादयति एव चंद्रग्रहणेन समये पृथ्व्याः महच्छाया चंद्रे पतति। During sun eclipse, the moon covers the sun, and during moon eclipse, the great shade of. महोदय ध्वनिः स्पष्टमस्ति, किञ्चित् न्यूनम् अस्ति, किञ्चित् वर्धयितुं। श्रूयते वा न? आम्, इतोपि किञ्चित् वर्धनम् आवश्यकम्। प्रयत्नं करोमि। आम् महोदय, अग्रे गच्छतु, तदा जानीमः। पंचमं श्लोक ज्ञानास्तधूमकेतूनां मण्डलयाश्चाष्टमान्तरे 3,70,03,000 एकविंशति संख्याकाः यर्तन्ते धूमकेतवः। बृहत् विमानशास्त्र अवकाशे इति कथयति। अवकाशे तत्र 3,07,03,000 एकविंशति संख्याका यर्तन्ते धूमकेतवः। 3 कोटि धूमकेतु चरति, धूमकेतवः चरति। There are 3,07,03,221 comets in all. षठः श्लोक विद्युत् गर्भास्तेषु धूमकेतवः शतसहस्रकाः महाकालदयो रौद्रा विद्युत् 12 लोचनाः तेषु 12 संख्याकाः प्रशस्ता धूमकेतवः इति अपि विमानशास्त्रम्। Out of 800, very few are very fierce. 12 out of these are again powerful.
तत् अष्टसहस्र धूमकेतवः रौद्रः अस्ति, तत एव द्वादशः अतिरौद्रः अस्ति। सप्तम, अयं गोः प्रश्निर्क्रमित असन्दन्मातरं पुरः पितरं च प्रेम्स्त्वः। ऋग्वेद। चंद्रमा पृथ्व्या उपग्रह भवति, अतः पृथ्व्या परितः परिक्रमते। पृथ्वी सूर्यस्य परितः परिक्रमते। The moon, being the satellite of Earth, revolves around Mother Earth, which in turn follows its revolution around self-luminous father, that is sun. इति ऋग्वेद प्रतिपाद्यते। अष्टश्लोक। योजनानि शतान्यष्टौ भूकर्णो द्विगुणानि च त्वद्वद्गर्तो दशगणात् पदं भूरिधिव भवेत्। सूर्य सिद्धांत। पृथिव्याः कर्ण अष्टशतं योजनम् अस्ति, अतः तस्य परिधि द्विगुणानि 10 वर्गमूलस्य। Radius of Earth 800 yojans, एक योजन 8.5 kilometers. Hence circumference is 800 multiplied by 2 into root of 10, that is 3.14. So 5026 yojans, or 5026 multiplied by 8 is 40,221 kilometers, which is correct to the today's calculation. नवः श्लोक। आकृष्टशक्तिश्च महितया हस्तं कुरु स्वाभिमुखं स्वशक्त्या, आकृष्यते तत्पतीव भाति समय समान्तत्वपतित्वं हे। सिद्धांत शिरोमणि। पृथ्व्या महत् स्वस्थम् आकृष्यते, तस्य स्वशक्त्या स्वाभिमुख आकर्षणम्। तत्पदार्थ पतितम् एव दृश्यते, परन्तु समाकर्षिता सर्वे दिग्भ्यः किमर्थं पतति? Massive celestial bodies are attracted powerfully towards Earth by her own force. They appear to fall as a result of such attraction. लेकिन उनको चारों तरफ से फोर्स होने की वजह से वो कैसे गिर सकते हैं? How can they fall? दशम श्लोक। तथा च स्मर्यते योजनानां द्वे शते द्वे च योजने एकेन निमिषार्धेन क्रममान नमोस्तुते। इति ऋग्वेद। स्पीड ऑफ लाइट के बारे में है। तथा स्मर्यते द्वेदे अधिक द्वेदे शतं योजन प्रकाशः अर्धनिमिषे क्रमणं करोति। अतः अधुनातन गणनायापि समान परिणाम लभ्यते। It is remembered that sunlight travels 2202 yojans per half minute. 2202 yojan 9 into 9.6, 21144 miles per half minute. तो फुल मिनट के लिए डबल करने से 42288 पर मिनट, और एक निमिष का 4.4 सेकंड, उसके हिसाब से 1.86087 miles per second, which is correct to the latest calculation of science. धन्यवाद आचार्य। धन्यवादः गोरे महोदय। बहु सम्यक् प्रस्तुति। धन्यवाद। अधुना अहं हेमा पै भगिनी आह्वयामि। सा कार्यक्रमविषये स्वस्य विचारः प्रकटयति। नमस्तेभ्यः। अद्यतनकार्यक्रमः तु बहु सम्यक् आसीत्। सर्वे बहु उत्तमरीत्या प्रस्तुतिं कृतवन्तः। अपेक्षा भगिनी, पल्लवी भगिनी, मुकुल महोदय, विद्या भगिनी, अल्पा भगिनी च
वत्सला भगिनी, प्रमोदिनी भगिनी, माधव महोदय सर्वे विज्ञानविषये संस्कृते विज्ञानं किम् अस्ति इदं उक्तवन्तः। संस्कृते विज्ञानम् एव अस्ति, अन्यत् किमपि नास्ति। वयं विज्ञानं वदामः चेत् वयं सर्वे देशान् पश्यामः। अस्माकं मनसि अस्ति भारतदेशे तु बहु इतोपि अग्रसरः न अस्ति देशः इति वयं चिन्तयामः। परन्तु इदानीम् अस्माकं मनसि एतत् दृढनिश्चयं भवेत्, किं वयं संस्कृतं जानीमः चेदेव अस्माकं संस्कृतिं जानीमः। अस्माकं संस्कृतिं ज्ञातुं संस्कृतस्य आवश्यकता बहु अस्ति। यहाँ जो भी इधर आए हैं सब लोग, मेजॉरिटी सब लोगों को संस्कृत आता होगा, सब ने अच्छे से समझा होगा। कुछ लोगों के लिए नहीं समझा होगा, कुछ क्लिष्टता महसूस हुई होगी, लेकिन जब हम संस्कृत को जानेंगे तभी जानेंगे कि हमारी संस्कृति में क्या है, क्या था हमारा देश और क्या हो सकता है अगर हम सब जानेंगे तो। जब भी हम देखते हैं पाश्चात्य देशों को, वो बहुत आगे बढ़े हैं, वेरी एडवांस्ड कंट्रीज इत्युक्ते साइंस के विषय में तो वो बहुत आए हैं, हम बहुत पीछे हैं। ऐसा हमारे की प्रस्तुति देखने के बाद हमको लगता है वो लोगों का जो अभी का एडवांस जो क्या डिस्कवरीज हैं, ये तो हमारे ऋषि मुनियों ने सहस्रों सैकड़ों वर्षों पहले ही बताया है। हमको ही नहीं मालूम। क्यों नहीं मालूम है हमको ये सब? क्योंकि हमको संस्कृत आता ही नहीं है। वो जो भाषा में उन्होंने ये लिखा है वही नहीं आ रहा है हमको। जिस भाषा में ये संस्कृति है वो भाषा हमको नहीं आती है, तो हम संस्कृति को कैसे जानेंगे? इसलिए इसकी अभी हमको मालूम पड़ रहा है कि संस्कृत कुछ सीखने का है। ये सबको मालूम पड़ा होगा अभी तो। इसलिए मैं सबसे अनुरोध करूंगी, आप सीखिए, आपके आजू बाजू में जो है उनको प्रोत्साहित कीजिए। मुख्यतः युवा लोगों के लिए, उनके लिए बोलिए, छोटे बच्चों के लिए बोलिए, क्योंकि वो आगे जाके हमारे देश को, उनको भी संस्कृत अभी से करेंगे तो अभी से वो हमारे ग्रंथों को पढ़ेंगे, हमारी संस्कृति को जानेंगे, तब जाके वो हमारे संस्कृति के बारे में ज़्यादा जान सकते हैं, हमारे देश को यहाँ से कहीं आगे ले जा सकते हैं। सो सबसे रिक्वेस्ट है, मेरा हृदय से रिक्वेस्ट है, सब लोग संस्कृत से जुड़िए। हमारे संस्कृत हड़प भाग के भारती से संगमम के साथ जुड़िए, हमारे कुटुंब में आ जाइए और हमारा ये जो मकसद है कि घर घर में संस्कृत, गृहे गृहे संस्कृतम, अस्माकं भाषा एव, अस्माकं गृहे अपि भाषा एव संस्कृतं भवेत्। एतादृश आविश्वं वयं प्रसारयामः। अस्तु, अविनाश महोदय बहु सम्यक् रीत्या निर्वहणं कृतवान्। भवतः कृते अहं धन्यवादं समर्पयामि। सर्वे बहु उत्साहेन अभिनंदनानि। यहाँ बहुत अपना समय देके सब लोग यहाँ आए हैं, हमारी प्रस्तुति देखे हैं, हमने प्रशंसा भी बहुत सारे चैट्स में आए हैं। सब के लिए हृदयपूर्वक धन्यवाद। अस्तु, धन्यवाद भगिनी। इदानीं सर्वा प्रस्तुतिः समाप्ता जाता, अथ एकात्मता मंत्रेण कार्यक्रमस्य समापनं कुर्मः। कोऽपि अनुगायति वा? महोदय, किञ्चित् तस्मात् पूर्वम् उपसंहारं
कर्तुम् इच्छामि. So as all of you have just witnessed the huge treasure of scientific knowledge which has been expounded through our tradition, and because our language is Sanskritam, so it has been expounded in Sanskritam. Therefore, the significance of our knowledge cannot be overstated. तो ये हम सभी का कर्तव्य है कि जो ज्ञान परंपरा हमारी अपनी है उस ज्ञान परंपरा का अनुसरण हम करें, और उस ज्ञान परंपरा की भाषा है संस्कृत. तो संस्कृत भारती आप सब जैसे जानते हैं इस कार्य में कार्यरत है. पिछले 39 वर्षों से हर घर में भारत में संस्कृत हो इस लक्ष्य को साकार करने के लिए प्रयासरत है. और ये लक्ष्य तभी सिद्ध हो सकता है जब हम सभी, एवरी वन ऑफ अस, सभी भारतीय इस लक्ष्य के लिए अपना कुछ समय दें, कुछ योगदान दें, कुछ समय दें, कुछ श्रद्धा इसके प्रति करें. तभी लोग जानते हैं कि समय का ही हम अभाव अनुभव करते हैं, लेकिन जो महत्वपूर्ण है उसके लिए हम समय निकाल सकते हैं. प्रतिदिन 24 घंटों में जो महत्वपूर्ण है उसके लिए हमारे पास समय है. 4 घंटे, 6 घंटे, 9 घंटे, 10 घंटे भी हम निकालते हैं. इसलिए इसका महत्व हम यदि जाने तो अवश्य इसको, इस भाषा को, इस परंपरा को, इस विज्ञान को, इसमें स्थित सभी ज्ञान को हम अपने पीढ़ी और आगे की पीढ़ियों के लिए उपलब्ध कराने के लिए अवश्य हम समय निकाल सकेंगे. इसीलिए आप सभी संस्कृत भारती के कुटुंब के ही सदस्य हैं. So this what you have seen today is only the tip of the iceberg. 95% of the literature and the granthas in Sanskritam are either in the field of science or in the field of arts or in the field of medicine or in multifarious other knowledge systems. Only 5% is religious scriptures or spiritual material. So each one of us, being a Bharatiya, has a duty for us to make Samskrita Bharati's goal of having Sanskritam in every home come true. So please spread this and also be involved yourself. There are many ways in which you can be involved. You can contact any of the Karyakartas who have presented today. You can visit facebook.com/SB-Hadapsar for the details on our Bhaga. The central website of Samskrita Bharati is www.samskritabharati.in. Kripaya chat box madhye sthapayantu Karyakartaraha. Please put it in the chat box so that everybody can get it. And lot of information you will get there, and also in our Facebook page. Please follow our Facebook page. This is the Facebook page for Samskrita Bharati Hadapsar. Please Karyakartaraha tasyapi sanketam sthapayantu. Please put the link for that also. By being a part of this parampara, we can ensure that our knowledge systems will become as significant and as flourished as they were when we had Akhanda Bharatam in our history. 700 years of invasion and attacks have caused some gaps, but if we wish, we can revive our glorious past and we can again have the same glory as we had during Akhanda Bharata time, and Bharatam can again be a Vishwaguru. Jai tu Sanskritam, Jai tu Bharatam. धन्यवाद जनार्दन महोदय. अथ एकात्मता मंत्रेण कार्यक्रमस्य समापनं कुर्मः. क वा को अनुगायन्ति? अहं गायामि महोदय. यं वैदिका मंत्रदुष पुराणाः
यं वैदिका मन्त्रदशः पुराणाः इंद्रं यमं मातिरिश्वानमाहुः इन्द्रं यमं मातरिश्वानमाहुः वेदान्तिनो निर्वचनीयमेकम् वेदान्तिनो निर्वचनीयमेकम् यं ब्रह्म शब्देन विनिर्दिशन्ति यं ब्रह्म शब्देन विनिर्दिशन्ति शैवायमीशं शिव इत्योचनम् शैवायमीशं शिव इत्यवोचन् यं वैष्णवा विष्णुरुतिस्तुवन्ति यं वैष्णवा विष्णुरिति स्तुवन्ति बुद्धस्ततार्हन् इति बौद्धजैनाः बुद्धस्तथार्हन् इति बौद्धजैनाः तत्श्री अकालेति सिक्खः सन्तः सत्श्री अकालेति च सिक्खसन्तः शास्तेऽसि केचित् प्रकृतिः कुमाराः शास्तेति केचित् प्रकृतिः कुमारः स्वामीति मातेति पितेति भक्त्या स्वामीति मातेति पितेति भक्त्या यं प्रार्थयन्ते जगदीशितारम् यं प्रार्थयन्ते जगदीशितारम् स एक एव प्रभुरद्वितीयः स एक एव प्रभुरद्वितीयः जयतु संस्कृतं जयतु भारतम। सर्वेभ्यः बहवः धन्यवादः। कार्यक्रम अभी समाप्त जातः। धन्यवादः। शुभरात्रि। नमो नमः सर्वेभ्यः। धन्यवादाः। धन्यवादः सर्वेभ्यः। धन्यवादः सर्वेभ्यः।